नमो नमः। नमः सर्वेभ्यः। मित्राणि, भवतां सर्वेषां हार्दं स्वागतम्। अद्य एसएसबी परीक्षायाः सिद्धतां ये कुर्वाणाः वर्तन्ते तेषां कृते एका परीक्षा समायोजिता। एसएसबी यूनिट 5 मॉक टेस्ट मया एव आयोजिता आसीत्। तर्हि तस्यां परीक्षायां बहवः परीक्षाम् अलिखन्। तस्य प्रश्नपत्रस्य अधुना अवलोकनं क्रियते। केवलं प्रश्नस्य उत्तरं नास्ति, प्रत्येकं प्रश्नस्य आलोचनापि क्रियते। सप्रमाणं किमर्थम् एतत् उत्तरं भवति, अन्यत् किमर्थं न भवति। अतः भवन्तः धैर्येण अन्तं यावत् पश्यन्तु। एकवारं यदि एते प्रश्नाः अवलोक्यन्ते तर्हि परीक्षायाः कृते अवश्यं सहकारकं भविष्यति प्रश्नपत्रम् इदं। तर्हि परीक्षायाः पूर्वम् एकवारं यदि भवन्तः एतान् प्रश्नान् अवलोकयन्ति, एतैः प्रश्नैः यदि सिद्धता क्रियते तर्हि अवश्यं भवन्तः सफलाः भविष्यन्ति इति अहम् आशासे। अस्तु, भवतां सर्वेषां स्वागतं व्याहृत्य परीक्षाम् इमां लिखामः। तर्हि भवन्तः गूगल फार्म् द्वारा अपि परीक्षां लेखितुं शक्नुवन्ति। अहं डिस्क्रिप्शन् मध्ये एतस्य लिङ्क् स्थापयामि। ये इच्छन्ति परीक्षां दातुं ते स्वस्य मूल्याङ्कनाय परीक्षां लेखितुम् अर्हन्ति। तर्हि चलतु पश्यामः। तर्हि अत्र एतादृशाः अंशाः भवन्ति। भवद्भिः नाम दातव्यं भवति। पश्यतु, स्वस्य ईमेल ID, पुनः भवान् पठितवान् वा, हाव् यू रीड द कंटेंट इन यूनिट 5। यदि संपूर्णं पठितं तर्हि येस् इति करोतु, यदि नास्ति तर्हि नो करोतु। अथवा कापि समस्या आसीत् तर्हि भवान् अत्र लेखितुं शक्नोति। पुनः आर् यू इंट्रेस्टेड फॉर दिस टेस्ट, भवतः इच्छा अस्ति वा परीक्षां लेखितुम्, अथवा बलात् लिखति। केवलम् अजित् महोदयः उक्तवान् अतः लिखामि तथा नास्ति खलु। यदि इच्छा अस्ति तर्हि येस् इति करोतु। तदनन्तरम् अत्र प्रश्नपत्रम् आगच्छति। अत्र सूचनाः सन्ति। सर्वेषां प्रश्नानां समाधानम् अनिवार्यं नास्ति, यतोहि परीक्षायां नेगेटिव् मार्किङ्ग् भवति। तर्हि नेगेटिव् मार्किङ्ग् भवद्भिः ज्ञातं स्यात्। यदि एकः अशुद्धं भवति, एकः प्रश्नः अशुद्धं भवति तर्हि 0.5 मार्क्स् कट् भविष्यति। तर्हि अतः सावधानेन अस्माभिः प्रश्नस्य उत्तरं देयं भवति। अतः यदि प्रश्नस्य उत्तरं न ज्ञायते तर्हि त्यजतु। अत्र 50 प्रश्नाः भविष्यन्ति। 50 प्रश्नाः प्रमुखाः वर्तन्ते यूनिट 5 इति अंशस्य। अतः एते प्रश्नाः एव परीक्षायाः कृते अवश्यम् अवलोकनीयाः भवन्ति। तत्र प्रत्येकं प्रश्नस्य कृते 1.5 मार्क्स् भवति, सार्धैक अङ्कः। तर्हि आहत्य 150 मार्क्स् इत्यस्य परीक्षा भविष्यति एसएसबी परीक्षायां। तत्र 100 प्रश्नाः भविष्यन्ति। यदि भवन्तः इच्छन्ति अन्येपि परीक्षां लिखन्तु तर्हि एतत् लिङ्क् भवन्तः स्वमित्रैः सह अथवा छात्रैः सह शेर् कर्तुं शक्नुवन्ति। चलतु प्रथमं प्रश्नं पश्यामः। तर्हि प्रथमः प्रश्नः आगच्छति। साहित्यदर्पणानुसारं काव्यं कतिविधं भवति? तत्र त्रिविधं, चतुर्विधं, पञ्चविधं, द्विविधम् इति अस्ति। तर्हि वयं जानीमः काव्यं द्विविधं भवति, दृश्यकाव्यं, श्रव्यकाव्यम् इति। दृश्यश्रव्यत्वभेदेन पुनः काव्यं द्विधा मतम् इति उक्तमासीत्। पुनः तत्र गुणीभूतव्यङ्ग्यकाव्यं, पुनः उत्तमकाव्यमिति व्यङ्ग्यकाव्यम् इति तत्र द्विविधा विभज्यते साहित्यदर्पणकारेण। तर्हि साहित्यदर्पणानुसारेण काव्यं कतिविधं भवति? द्विविधं भवति। तर्हि एतस्य उत्तरं भविष्यति एतत्। तदनन्तरं पश्यामः। अन्तर्जवनिकासंस्थैः सूचना का भवति? तत्र अन्तर्जवनिकासंस्थैः नाम यदा कश्चन पात्रविशेषः वृत्तवर्तिष्यमाणानां कथांशानां सूचनां ददाति, पुनः सः जवनिकायाः अन्तः तिष्ठन् यदि सूचनां ददाति
तर्हि तत्र किमुच्यते, कः अर्थोपक्षेपकः भवति? तर्हि अस्माभिः ज्ञायते अत्र अङ्कावतारः, चूलिका, अङ्कास्यम्, अङ्कमुखमिति अस्ति। तर्हि एतस्य उत्तरं भविष्यति चूलिका इति। तदनन्तरम् अग्रे चलामः। कति अर्थप्रकृतयः सन्ति? कर्ति अर्थप्रकृतयः सन्ति इति। तर्हि अर्थप्रकृतीनां संख्या का इति प्रश्नः आगच्छति। तर्हि अस्माभिः द्रष्टुं शक्यते अर्थप्रकृतयः कति वर्तन्ते इति। परीक्षायाः यः पाठ्यक्रमः निर्दिष्टः अस्ति तत्रैव लिखितमस्ति 5 अर्थप्रकृतयः इति। तर्हि एतस्य उत्तरं भविष्यति 5 भवद्भिः ज्ञातुं शक्यते। तदनन्तरम् अस्ति अलङ्कारविषये प्रश्नः। विना हेतुं कार्योत्पत्तिः का? अत्र हेतुः नाम कारणं भवति। हेतुः नाम कारणं। तर्हि हेतुं विना कार्यस्य उत्पत्तिः कथम्? अहम् उक्तवान् हेतुः नाम यथा इदानीं धान्यम् अस्ति, धान्यं तु हेतुः वर्तते। कार्यम् अस्ति तण्डुलं। तर्हि हेतुः नास्ति परन्तु कार्यमस्ति, तत् न सम्भवति दर्शनशास्त्रेण उच्यते। तर्हि हेतुं विना कार्योत्पत्तिः यदि भवति तर्हि तत्र कः अलङ्कारः भविष्यति? तर्हि विभावना, निदर्शना, स्वभावोक्तिः, समासोक्तिः इति अस्ति। तर्हि अहं पूर्वमेव उक्तवान् यदि हेतुं विना कार्योत्पत्तिः भवति तर्हि तत्र विभावना इति अलङ्कारः भविष्यति। तर्हि विभावना इति उत्तरं भविष्यति। तदनन्तरं साहित्यदर्पणे उत्प्रेक्षायाः कति भेदाः स्वीकृताः? उत्प्रेक्षालङ्कारस्य कति भेदाः भवन्ति इति अत्र अस्ति प्रश्नः। तर्हि अत्र विकल्पेषु 167, 176, 112 and 174 इति अस्ति। तर्हि भवद्भिः किञ्चित् सावधानेन उत्तरं देयं भवति, यतोहि एतस्य उत्तरं भविष्यति 176। सम्पूर्ण उत्प्रेक्षायाः कति भेदाः? 176 भेदाः सम्भवन्ति। तदनन्तरं तत्र वाच्योत्प्रेक्षायाः इति कति भेदाः सम्भवन्ति इति प्रश्नः आगच्छति। तर्हि अस्माभिः ज्ञातुं शक्यते वाच्योत्प्रेक्षायाः भेदाः भवन्ति 112 इति। परन्तु अत्र उत्प्रेक्षायाः कति भेदाः आहत्य यदि प्रश्नः भवति तर्हि 176 इति भवति। 176 - 112 यदि क्रियते तर्हि 64 इति भेदाः भवन्ति प्रतीयमान उत्प्रेक्षायाः। तदनन्तरम् अवान्तरार्थविच्छेदे अच्छेदकारणं किं भवति? यत्र कथांशस्य विच्छेदः भवति तदानीम् अच्छेदकारणं किमुच्यते? बीजं, बिन्दुः, कार्यं, प्रकरी इति अस्ति। तर्हि एतस्य उत्तरं भविष्यति बिन्दुः। एतस्य सम्यक् उत्तरं भविष्यति बिन्दुः। तदनन्तरं साहित्यदर्पणे कति परिच्छेदाः सन्ति? सरलः प्रश्नः अस्ति चेदपि कदाचित् परीक्षायां प्रश्नः सम्भवति, यतोहि सर्वे कठिनाः प्रश्नाः न भविष्यन्ति। सर्वेषां छात्राणां स्तरः समानः नास्ति, अतः प्रश्नाः सर्वेषां छात्राणां बुद्ध्यनुसारं भविष्यति। तत्र केचन उत्तमाः भवन्ति, केचन अधमाः भवन्ति, स्वल्पमतयः भवन्ति, सर्वेषां शास्त्रमपि भिन्नम् अस्ति। अतः सरलः प्रश्नः अपि आगच्छति, अस्माभिः तत्रापि सावधानतया उत्तरं देयं भवति। उत्कण्ठावशात् तत्र अशुद्धं भवति बहुनां। तर्हि अत्र साहित्यदर्पणे कति परिच्छेदाः भवन्ति? 8, 10, 9, 12। तर्हि एतस्य उत्तरं भविष्यति 10 इति। तदनन्तरं व्रीडाकरं कर्म कुत्र अदर्शनीयं भवति? अदर्शनीयं नाम दर्शयितुं न शक्यते। तत्र नाटकं यदा क्रियते नाटके तत्र सर्वेषाम् अंशानां दर्शनं न भवति। तर्हि एतत् वस्तुतः नाटकस्य अंशः नास्ति, एतत् अस्माभिः अङ्के एव भवति। अङ्के व्रीडाकरं कर्म न लज्जाकरं। व्रीडा नाम लज्जा। तर्हि लज्जास्पदं यथा हननं, मलमूत्रादीनां विसर्जनं, एतादृशं कर्म, अपहरणं, विवाहादिकम्, एतत् सर्वं तत्र अङ्के कर्तुं न शक्यते। तर्हि एतस्य उत्तरं भविष्यति अङ्क इति। तदनन्तरं पादाहतं यदुत्थाय मूर्धानम् अधिरोहति स्वस्थादेवापमानेपि देहिनस्तद्दुरं रजः तद्वरम् इति अस्ति। वस्तुतः अत्र तद्दुरं न भवति, तद्वरम् इति। टङ्कणे दोषः अस्ति, वरं तद्वरम् इति भवति। तर्हि यदि यथा इदानीं पादेन आहूतं रजः मूर्धानं प्रति गच्छति, परन्तु स्वस्थाः सन्ति यदि जनाः अपमानेन अपि, तर्हि अत्र वस्तुतः एतत् बलरामस्य उक्तिः वर्तते शिशुपालवधे।
यदा तत्र एते ये सन्ति यादवजनाः तेषां यदुकुलस्य जनाः अपमाने अपि तथैव तिष्ठन्तः सन्ति तर्हि तत्र एषा उक्तिः उच्यते। तर्हि एतस्य उत्तरं भविष्यति अस्माभिः द्रष्टुं शक्यते अत्र अप्रस्तुतप्रशंसा, अत्र समासोक्तिः अप्रस्तुतप्रशंसा अर्थान्तरन्यासः विशेषोक्तिः अस्ति। तर्हि अप्रस्तुतप्रशंसा इति एतस्य उत्तरं भविष्यति। अहं किञ्चित् वक्तुम् इच्छामि। अप्रस्तुतप्रशंसा इति अलङ्कारं ये पठितवन्तः तस्य किञ्चित् लक्षणं भवन्तः पश्यन्तु। तत्र लक्षणे यदि वयं पश्यामः तर्हि क्वचित् विशेषः सामान्यात् सामान्यं वा विशेषतः कार्यान्निमित्तं कार्यं च हेतोरथसमात् समम्। अत्र अप्रस्तुतात् प्रस्तुतं गम्यते। यदि अप्रस्तुतात् प्रस्तुतं गम्यते तर्हि अप्रस्तुतात् यः अप्राकरणिकः अस्ति पादाहतं यदुत्थाय इति अप्रस्तुत वर्तते, तस्मात् एव प्रस्तुतं गम्यते। यदूनां यदुवंशानाम् अपमानेन अपि स्थिरतम अत्र ज्ञायते। तर्हि वस्तुतः अप्रस्तुतात् यदि प्रस्तुतं गम्यते व्यज्यते व्यङ्ग्यत्वेन ज्ञायते तर्हि तत्र अप्रस्तुतप्रशंसा भवति। तर्हि एतस्य उत्तरं भविष्यति अप्रस्तुतप्रशंसा इति। तदनन्तरं प्रश्नः आगच्छति वस्तु कतिविधं साहित्यदर्पणे। यतोहि साहित्यदर्पणस्य परीक्षा भवति। वस्तुतः नाट्यवस्तु कतिविधम् इति अत्र प्रश्नः अस्ति। तर्हि 2 3 4 5 इति भवति। कतिविधं? द्विविधं त्रिविधं चतुर्विधं पञ्चविधम् इति। तर्हि एतस्य उत्तरं भविष्यति द्विविधं। तर्हि किं किं वस्तु? आधिकारिकम् अन्यत् भवति प्रासङ्गिकं। प्रासङ्गिकं कथावस्तु यत् अस्ति तत्तु उपकारकं भवति। प्रासङ्गिकं भवति। भवन्तः अत्र लेखने किञ्चित् असौविध्यं भवति यतोहि अहं दूरवाण्यां लिखामि। भवन्तः ये पठितवन्तः ते जानीयुः। वस्तु द्विविधं भवति प्रासङ्गिकम् आधिकारिकं। तदनन्तरं निर्वहणसन्धेः कति अङ्गानि भवन्ति? निर्वहणसन्धिः वर्तते। सन्धिः 5 विधा मुखं प्रतिमुखं गर्भ विमर्श निर्वहण इति। तर्हि यदा सम्पूर्ण आहत्य सन्धिविषये प्रश्नः आगच्छति तदानीं 64। तर्हि तत्र गर्भसन्धौ पुनः निर्वहणसन्धौ एकः विचारः अस्ति। एकत्र प्रशस्तिः एकत्र प्रशंसा उभयोः एकस्य ग्रहणं क्रियते। तर्हि यदि पृथक्त्वेन प्रश्नः आगच्छति निर्वहणसन्धेः कति अङ्गानि सन्ति तर्हि 14 भविष्यति। यदि गर्भसन्धेः कति अङ्गानि सन्ति तर्हि 13 भविष्यति। परन्तु आहत्य कति सन्धि अङ्गानि सन्ति? आहत्य 5 सन्धिषु कति अङ्गानि भवन्ति? 64। तर्हि निर्वहणसन्धेः कति अङ्गानि भवन्ति? 14 अङ्गानि सन्ति। तर्हि तस्य उत्तरं भवति 14। अग्रे चलामः। श्लिष्टैः पदैः अनेकार्थाभिधाने कः इष्यते? अनेकार्थावस्थितिः शब्दावस्थितिः यदा अनेकार्थः भवति, एकस्य शब्दस्य यदा अनेकः अर्थः भवति तर्हि तदानीं सः कीदृशः शब्दः भवति? श्लिष्टैः पदैः। अत्र श्लिष्ट इति पदमस्ति अतः श्लेषः इति ज्ञायते एव। वक्रोक्तिः समासः वृत्तिः श्लेषः। तर्हि वृत्तिः तु परार्थाभिधानं वृत्तिः भवति। समसनं समासः भवति। पुनः अन्यस्य अन्यर्थकं वाक्यम् अन्यथा योजयते इति तत्र वक्रोक्तिः भवति। तर्हि अत्र श्लिष्टैः पदैः श्लिष्ट इति पदत्वेन श्लेषः इत्यस्य ग्रहणं भवति। सरलतया वयं परीक्षायां ज्ञातुं शक्नुमः। पुनः अनेकार्थस्य अभिधाने श्लेषः भवति। यदा इदानीं के इति अस्ति तर्हि के इति एकमेव पदं, परन्तु के इत्यनेन कः कौ के इति सर्वनामपदस्य बहुवचने अपि भवति, प्रथमा बहुवचने। पुनः क इति शब्दस्य सप्तमी एकवचने अपि के भवति। के नाम जले। तर्हि एकः एव शब्दः अर्थद्वयं द्योतयति, परन्तु अत्र शब्दस्य भङ्गः नास्ति, अतः अत्र श्लेषः अभङ्गः श्लेषः भवति। तदनन्तरं नान्दी कतिविधा वर्तते इति प्रश्नः आगच्छति। नान्दी देवद्विजनृपादीनां स्तुतिः यस्मात् प्रयुज्यते। तर्हि यत्र स्तुतिः क्रियते सा नान्दी कतिविधा वर्तते? साहित्यदर्पणकारेण नान्दी द्विधा कल्पिता। 8 पदा नान्दी पुनः 12 पदा नान्दी इति। तर्हि अत्र नान्दी कतिविधा वर्तते? द्विधा वर्तते। तदनन्तरं श्लिष्टे एकं यदि त्यजामः तर्हि उत्तरम् अग्रे पायिण्ट् न्यूनं भविष्यति। अतः प्रत्येकमपि प्रश्नस्य उत्तरं सम्यक्तया अस्माभिः देयं भवति।
तदनन्तरं प्रश्नः आगच्छति भरतमुनेः मतानुसारं पूर्वरङ्गस्य कति अङ्गानि भवन्ति। भवन्तः किञ्चित् पूर्वरङ्गं यदि पश्यन्ति तत्र द्रष्टुं शक्नुवन्ति। पूर्वरङ्गस्य अङ्गविषये उक्तं, यद्यपि अस्य बहूनि अङ्गानि भवन्ति, भूयांसि अङ्गानि भवन्ति, तथाप्यवश्यं कर्तव्या नान्दी विघ्नोपशान्तये इति उच्यते। तर्हि प्रत्याहारादिकानि अङ्गानि अस्य भूयांसि यद्यपि तथाप्यवश्यं कर्तव्या नान्दी विघ्नोपशान्तये इति ग्रन्थकारः लिखति। तर्हि साहित्यदर्पणकारः भूयांसि इति लिखति। अङ्गानि कति? भूयांसि। भूयांसि नाम अनेकानि नैकानि अङ्गानि भवन्ति। परन्तु कति इति प्रश्नः आगच्छति, संख्याविषये यदा प्रश्नः आगच्छति तदानीं वयं किं कुर्मः? तर्हि तदानीं क्लेशः भवति। तदानीं क्लेशः भविष्यति। तर्हि वयं किं कर्तुं शक्नुमः? तर्हि तत्र संख्या द्रष्टव्या। संख्याविषये तत्र आगच्छति, वयं ज्ञातुं शक्नुमः यत् यदा वयं संख्यां पश्यामः तर्हि संख्यायां भरतमुनिः अपि वदति, शारदातनयः अपि वदति। तर्हि शारदातनयमहोदयस्य मतानुसारं वस्तु नाम या भवति संख्या, पूर्वरङ्गस्य संख्या तत्र 22 वर्तते। परन्तु अत्र भरतमुनिः इति उक्तम् अस्ति, नाम्ना उक्तं वर्तते। तर्हि नाम यदि अस्ति भरतमुनेः मतानुसारं संख्या भवति 20। एतत् उत्तरं सम्यक् भवति। तदनन्तरं वयम् अग्रे चलामः। अग्रिमः प्रश्नः अस्ति, भारतीवृत्तेः कति अङ्गानि वर्तन्ते? भारतीवृत्तिः वर्तते। वृत्तिः चतुर्विधा, तत्र कैशिकी, आरभटी, भारती इति अस्माभिः ज्ञायते। चतस्रः वृत्तयः सन्ति, परन्तु प्रत्येकं वृत्तेः अङ्गचतुष्टयं यदा वृत्तिविषये कति अङ्गानि इति प्रश्नः आगच्छति तर्हि 4 अङ्गानि भवन्ति। प्रत्येकमपि वृत्तेः 4 अङ्गानि भवन्ति। परन्तु अत्र भारतीवृत्तेः अङ्गं नास्ति इति उक्तं। तर्हि अत्र भारतीवृत्तेः अङ्गं प्ररोचना, वीथि, प्रहसनम्, आमुखम् इति 4 अङ्गानि भवन्ति। परन्तु अत्र आमुखं दत्तं नास्ति, उत्थापकः इति दत्तमस्ति। तर्हि एतत् अङ्गं न भवति भारतीवृत्तेः। तर्हि उत्तरं भविष्यति उत्थापकः। तदनन्तरं नभपलासपलासवनं पुरः स्फुटपरागपरागतपङ्कजं मृदुलतान्तलतान्त इति अग्रे श्लोकः वर्तते। अत्र कः अलङ्कारः अस्ति? अत्र कः अलङ्कारः सर्वेपि जानन्ति, प्रसिद्धम् उदाहरणमस्ति। अतः अत्र रूपकस्य, यमकस्य, श्लेषस्य, अनुप्रासस्य इति कस्य उदाहरणं वर्तते? एतत् यमकस्य एव भवति। यतोहि अत्र येन क्रमेण अत्र क्रमः वर्तते, तेनैव क्रमेण अत्र आवृत्तिः भवति। पलास पलास इति, पुनः पराग पराग इति। तर्हि अत्र यमक भवति। यत्र तथा स्थितिः भवति तत्र यमक अलङ्कारः वर्तते। तदनन्तरं यत्र दुरूहार्थस्वक्रियारूपवर्णनं क्रियते। दुरूहः अर्थः, दुरूहार्थः यदि ज्ञातं तदनन्तरम् अलङ्कारस्य बोधः भविष्यति। तर्हि दुरूहः नाम किं? कविमात्रवेद्यः यः विषयः भवति, कविः एव वर्णयितुं शक्नोति। तत्र डिम्भादेः यथा शिशोः, पशूनां, पक्षिणां वर्णनं यत्र क्रियते तर्हि तत्र कः अलङ्कारः भवति? ये पठितवन्तः ते ज्ञातुं शक्नुवन्ति। तर्हि भ्रान्तिमान्, विशेषोक्तिः, स्वभावोक्तिः, रूपकम्। अत्र स्वभावोक्तिः भविष्यति। यतोहि स्वस्य भावः स्वभावः, स्वक्रियारूपवर्णनं क्रियते, क्रियायाः पुनः रूपस्य वर्णनं क्रियते। तदनन्तरं श्लेषः कतिधा विभज्यते इति प्रश्नः आगच्छति। श्लेषः यः अस्ति सः कतिधा विभज्यते? तर्हि श्लेषः वस्तुतः प्रकारद्वयं भवति। एकवारं स्वरूपदृष्ट्या, एकवारं व्युत्पत्तिदृष्ट्या श्लेषस्य विभागीकरणं क्रियते। तर्हि श्लेषः कतिधा विभज्यते इति प्रश्नः आगच्छति। स्वरूपदृष्ट्या यदि पश्यामः 3धा विभक्तः, सभङ्गः, अभङ्गः, उभयात्मकः अथवा भङ्गाभङ्गः इति। परन्तु व्युत्पत्तिदृष्ट्या तत्र 8 भेदाः भवन्ति। तर्हि अत्र 3 इति नास्ति, 8 इति अस्ति। तर्हि श्लेषः कतिधा विभज्यते इति अस्ति, तर्हि 8धा इति। 8 प्रकारकश्लेषः भवति। वर्णश्लेषः, प्रत्ययश्लेषः, प्रकृतिश्लेषः, विभक्तिश्लेषः, पदश्लेषः इति अस्माभिः तत्र 8 भेदाः वर्तन्ते। तदनन्तरम् अग्रे चलामः। सूत्रधारस्य वाक्यं वा समादायार्थमस्य वा भवेत् पात्रप्रवेशश्चेत् तत्र का प्रस्तावना भवति? तर्हि यदि सूत्रधारः किञ्चित् वाक्यं वदति, पुनः तदेव वाक्यम् आदाय पात्रप्रवेशः भवति। सूत्रधारस्य यद् वाक्यम् अथवा तस्य अर्थः, अत्र अर्थस्य अपि
नाम वाक्यस्य यदि अर्थमपि आदाय पात्रस्य प्रवेशः भवति तत्र का प्रस्तावना। अहं पूर्वमपि उक्तवान् यदा पात्रस्य प्रवेशः भवति तत्र प्रस्तावना कीदृशी भवति, तत्रैव प्रस्तावना। पात्रप्रवेशः प्रमुखं भवति, पात्रस्य प्रवेशः कथं भवति इति भेदः वर्तते। कथोद्धातः, उद्घात्यकः, अवलगितं, प्रयोगातिशयः इति अस्ति। तर्हि अत्र कथायाः उद्घातः क्रियते सूत्रधारस्य, तर्हि अत्र सम्यक् उत्तरं भविष्यति कथोद्धातः इति। तदनन्तरम् आमुखे सूत्रधारेण सह न भवति। आमुखं प्रस्तावना एव, प्रस्तावना आमुखम् इति उच्यते। आमुखे सूत्रधारेण सह न भवति। तत्र एका कारिका अस्ति, नटी विदूषको वापि पारिपार्श्विक एव वा सूत्रधारेण सहिताः संलापं यत्र कुर्वते। तर्हि आमुखे सूत्रधारेण सह न भवति इति प्रश्नः अस्ति, नास्तिवाचकः। तर्हि कः न भवति, नायकः न भवति। नटी विदूषकः पारिपार्श्विकः भवति, तर्हि नायकः न भवति। प्रासंगिकं प्रदेशस्थं चरितं किमुच्यते। प्रासंगिकं कथावस्तु पुनः प्रदेशस्थं, झटिति आरभ्य झटिति समाप्यते। किञ्चिदेव कस्मिंश्चिदेव प्रदेशे तस्य कथावस्तुनः दर्शनं भवति, तर्हि तादृशी कथा किमुच्यते। तर्हि कथावस्तु प्रासंगिकं पुनः प्रदेशस्थम् अस्ति, व्यापी नास्ति। तर्हि व्यापी भवति चेत् पताका, तर्हि एकत्र अस्ति प्रदेशस्थं भवति चेत् प्रकरी भविष्यति। उत्तरम् अङ्कादौ वर्तते। अङ्कस्य आदौ अङ्कस्य आदौ कः वर्तते, प्रवेशकः, अङ्कावतारः, विष्कम्भकः, चूलिका इति। तर्हि एतस्य उत्तरं किं भविष्यति, अङ्कस्य आदौ कः भवति, विष्कम्भकः। अङ्कद्वयान्तः भवति प्रवेशकः, परन्तु अङ्कस्य आदौ विष्कम्भकः वर्तते। प्रकरणे नायकः न भवति। प्रकरणे कः नायकः न भवति, कीदृशः नायकः न भवति इति प्रश्नः। तर्हि प्रकरणे कीदृशः नायकः न भवति, तर्हि अत्र वीटः, पुनः वणिकः, विप्रः, अमात्यः इति अस्ति। तर्हि एतस्य उत्तरं भविष्यति वीटः। तदनन्तरं सूत्रधारगुणाकारः वर्तते। सूत्रधारगुणाकारः कः अस्ति, सूत्रधारगुणाकारः भवति सूत्रधारस्य गुणेन सह समानः वर्तते, गुणाकारः इति कथनेन। तर्हि अत्र सूत्रधारस्य गुणाकारः यः भवति सः पारिपार्श्विकः वा, विदूषकः वा, स्थापकः वा, प्रतिनायकः वा। प्रतिनायकः तु न भवति, खलनायकः सः भवति। पुनः अत्र विदूषकः अपि न भवति, कमेडियन्। पारिपार्श्विकः तु सः सूत्रधारस्य अनुचरः वर्तते, स्थापकस्य। तर्हि सूत्रधारगुणाकारः कः, स्थापकः एव भवति। तर्हि तस्य उत्तरं भविष्यति स्थापकः। तदनन्तरं परात्मना प्रकृतस्य संभावना का भवेत्। परात्मना प्रकृतस्य संभावना का भवेत्। यदि प्रकृतस्य संभावना क्रियते पुनः परात्मना, परात्मना इति प्रकृतः नाम किम्, उपमेयः। तर्हि परात्मना इति कथनेन उपमेयात् भिन्नः कः, उपमानः। तर्हि उपमानेन यदि उपमेयस्य संभावना क्रियते तर्हि तत्र कः अलङ्कारः, संभावना अस्ति चेत् भवेत् संभावनोत्प्रेक्षा, उत्प्रेक्षा एव भविष्यति। तर्हि उत्तरम् एतस्य भविष्यति उत्प्रेक्षा। उपमा तु न भविष्यति, समासोक्तिः रूपकम् एते न भवन्ति। तर्हि संभावना इति पदस्य श्रवणमात्रेण अत्र झटिति बोधः भवति, उत्प्रेक्षा इति। आहवे जगदुदण्ड राजमण्डलराहवे श्रीनृसिंहमहीपाल स्वस्त्यस्तु तव बाहवे इति। तर्हि अत्र कः अलङ्कारः वर्तते, यमकं, भ्रान्तिमान्, पुनः रूपकम्, अपह्नुतिः। तर्हि रूपकं रूपितारोपः, रूपितारोपः अत्र अस्ति। तर्हि श्रीनृसिंहमहीपाल स्वस्त्यस्तु तव बाहवे इति अत्र रूपकालङ्कारः भविष्यति। उदाहरणं दृष्ट्वापि अलङ्कारस्य ज्ञानं स्यात्, परीक्षायाम् एतादृशः प्रश्नः भवितुमर्हति। तदनन्तरं प्रकरणे कीदृशः रसः, अङ्गीरसः भवति, कः अङ्गीरसः वर्तते। तर्हि प्रकरणे अङ्गीरसः कः, वीरः, शृङ्गारः, हास्यः, करुणः। शृङ्गारः पुनः वीरः नाटके तु भवतः द्वे अपि अङ्गे अङ्गिरसत्वेन परिगण्येते, परन्तु प्रकरणे कीदृशः रसः अङ्गिरसः भवति, कः अङ्गिरसः नाम मुख्यरसः कः, तर्हि अत्र शृङ्गारः एव मुख्यरसः भवति। भवन्तः प्रकरणानि यदि पठन्ति तर्हि ज्ञातुं शक्नुवन्ति, तत्र शृङ्गाररसस्य प्राधान्यता वर्तते। तदनन्तरं फलावाप्तौ व्यापारः अतित्वरान्वितः भवति चेत् किमुच्यते, फलागमः, नियताप्तिः, प्रयत्नः, प्राप्त्यास। नाम इदानीम् अस्माभिः SSB परीक्षायाः सिद्धता क्रियते।
फलप्राप्तिनिमित्तं फलावाप्तौ यदि प्रयत्नः त्वरान्वितः भवति, अद्य परीक्षा जाता, परीक्षायां यदि अङ्काः न्यूनाः भवन्ति तर्हि भवतां मनसि इतोपि एकः भावः आगच्छति, अहम् इतोपि अधिकं पठिष्यामि, अधिकः श्रमः आवश्यकः। तर्हि तत्र किमुच्यते, सः फलागमः नियताप्तिः प्रयत्नः प्राप्त्या सा, तत्र प्रयत्नः एव भवति, चेष्टा प्रयत्नः, अतित्वरान्वितः व्यापारः प्रयत्नः भवति। कालं प्रवृत्तमाश्रित्य सूत्रधृक् यत्र वर्णयेत् तदा श्रेयश्च पात्रप्रवेशः। तर्हि अत्र अहं वक्तुम् इच्छामि, प्रवृत्तम् इति अस्ति, प्रवृत्तम् इति श्रवणमात्रेण प्रवर्तकम् इति भवति, पात्रस्य प्रवेशः अस्ति अतः प्रस्तावना। तर्हि अत्र अवलगितम् उद्धात्यकः प्रयोगातिशयः न भवति, तर्हि प्रवृत्तम् इति पदेन प्रवर्तकम् इत्यस्य बोधः भवति, उत्तरं प्रवर्तकं भविष्यति। अभिनयः कतिविधः भवति, प्रथमेव साहित्यदर्पणस्य षष्ठपरिच्छेदे आरम्भे एव उक्तमासीत् अभिनयः कतिविधः भवति इति। अभिनयः तत्र चतुर्विधः भवति, चतुर्विधः अभिनयः वर्तते। तर्हि अभिनयः कः नाम के अभिनयः, तस्य आहार्यः सात्विकः इति तत्र चत्वारः भेदाः वर्तन्ते अभिनयस्य। तर्हि अभिनयः कतिविधः इति प्रश्नः अस्ति, चतुर्विधः एव भवति। तदनन्तरं तत्र आङ्गिकवाचिकः आहार्यः सात्विकः इति तत्र अभिनयस्य भेदचतुष्टयं वर्तते। आङ्गिक नाम अङ्गद्वारा अभिनय, वाचिक नाम वाणीद्वारा अभिनय, आहार्य नाम वेशभूषाद्वारा अभिनय, अनन्तरं तत्र सात्विकः नाम भावादिभिः अभिनयः। तदनन्तरं प्रतिकूलतामुपागते हि विधौ विफलत्वम् एति बहुसाधनता इति इत्यत्र कः अलङ्कारः वर्तते इति आगच्छति। तर्हि अत्र अहं वदामि, ये पठितवन्तः ते ज्ञातुं शक्नुवन्ति। विधौ इति पदमस्ति, विधि इति इकारान्तपुल्लिङ्गशब्दस्य पुनः उकारान्तपुल्लिङ्गशब्द उभयत्रापि समाना स्थितिः भवति। तर्हि अत्र कः अलङ्कारः भवति इति प्रश्नः आगच्छति चेत् अत्र श्लेषः भवति, अत्र वर्णश्लेषः भवति, यतोहि इकारेण एव श्लेषः आगच्छति, तर्हि एतत् श्लेष अलङ्कारस्य उदाहरणं वर्तते। तदनन्तरम् उपेक्षावाचकः शब्दः नास्ति, वस्तुतः अत्र उत्प्रेक्ष्य, उपेक्षा न भवति, उत्प्रेक्ष्य, अत्र प्रेक्ष्य एवं प्रेक्ष्य इति भवेत्। टङ्कणे किञ्चित् दोषः, अहं टैपिङ्ग् समये किञ्चित् दोषम् आचरितवान्, क्षन्तव्यः अतः। तर्हि उत्प्रेक्षावाचकः शब्दः नास्ति इति पृच्छति, इव मन्ये खलु शङ्के इति। तर्हि एतस्य उत्तरं किं भविष्यति, खलु इति, यतोहि इव मन्ये शङ्के इति उत्प्रेक्षावाचकः शब्दाः वर्तन्ते। तदनन्तरं रामायणे सुग्रीवचरितं किं वर्तते, पताका प्रकरी कार्यं बीजं। सुग्रीवचरितं प्रदेशस्थं न भवति, व्यापकं भवति, किञ्चित् आरभ्य अग्रे अग्रे चलति। प्रायः सेतुबन्धनिर्माण पुनः आगमने रावणस्य मरणात् परमपि सुग्रीवः रामेण सह तिष्ठति। तर्हि सुग्रीवस्य वृत्तान्तं यत् भवति चरितं तत् कीदृशं भवति, व्यापकं वर्तते, पुनः प्रासङ्गिकं कथावस्तु अस्ति, अतः पताका भविष्यति। यदि प्रयोग एकस्मिन् प्रयोगहान्यः प्रयुज्यते तेन पात्रप्रवेशश्चेत् किं भवति, पात्रप्रवेशः अस्ति अतः प्रस्तावना, तर्हि प्रयोगे अन्यः प्रयोगः भवति, तर्हि प्रयोग इति शब्दस्य श्रवणमात्रेण प्रयोगातिशयः इति अस्माभिः ज्ञातव्यं। तर्हि एतस्य उत्तरं भविष्यति प्रयोगातिशयः। तदनन्तरम् अभिज्ञानशाकुन्तलस्य नान्दी कतिपदा वर्तते। सामान्यः प्रश्नः अस्ति, परन्तु अवधानं न भवति बहूनां, परीक्षायां पुनः साक्षात्कारे अपि प्रश्नः पृच्छ्यते। तत्र अष्टमूर्तीनां विषये शिवस्य अष्टमूर्तयः तत्र वर्णिताः सन्ति। तर्हि तत्र कतिपदा इति, नान्दी कतिपदा, मङ्गलाचरणं यद् वर्तते, तर्हि तत्र अष्टपदा, दशपदा, द्वादशपदा, सप्तपदा इति अस्ति। तर्हि अष्टपदा नान्दी वर्तते, उत्तरं भविष्यति अष्टपदा। तदनन्तरम् अङ्कोदरप्रविष्टः सबीजः अपरः अङ्कः कः, फलवान् अपि भवति, अङ्कोदरप्रविष्टः, एकस्मिन् अङ्के यदि अन्यः अङ्कः भवति तर्हि सः अङ्कः किमुच्यते, उदरप्रविष्टः, उदरः नाम गर्भः, तर्हि गर्भाङ्कः भवति। एकस्मिन् अङ्के इतोपि एकः अङ्कः भवति चेत् सः गर्भाङ्कः भवति। अङ्के अङ्कस्य उपस्थितिः अङ्कोदरप्रविष्टः इति अस्ति, तर्हि गर्भाङ्कः भवति। नाटके सन्धयः भवन्ति, कति सन्धयः वर्तन्ते नाटके, नाटके सन्धिसङ्ख्या का, तर्हि पञ्चसन्धिसमन्वितम् इति नाटकस्य लक्षणे अस्ति उक्तं। गोपुच्छाग्रसमं भवति, नाटकं ख्यातवृत्तं स्यात् पञ्चसन्धिसमन्वितं, तर्हि तत्र पञ्चसन्धयः भवन्ति। सान्द्रा चन्द्रमसो न कस्य कुरुते चित्तभ्रमं चन्द्रिका इति
उदाहरणं कस्य वर्तते? तर्हि सान्द्रा चन्द्रमसः न कस्य कुरुते इति। तर्हि यदि चन्द्रमसः किरण सान्द्रा चन्द्रिका चित्तभ्रमं कुरुते, अतः दुग्धारः नाम महिलाः अपि गोपालकाः अपि तत्र दोहनार्थं गच्छन्ति, काचित् रमणी अपि तत्र कुवलये कुमुदस्य कल्पनां करोति, एतत् सर्वं किञ्चित् भ्रमः भवति। तर्हि भ्रमः यत्र अस्ति तत्र भ्रान्तिः, यदि भ्रान्तिः भवति यथा शक्तिः अस्ति इति शक्तिमान्, तर्हि भ्रान्तिः अस्ति इति भ्रान्तिमान्, तर्हि कस्य उदाहरणं भविष्यति? भ्रान्तिमतः उदाहरणं भविष्यति। तदनन्तरम् असम्भववस्तुसम्बन्धनिर्देशना कतिविधा? तर्हि सम्भववस्तु असम्भववस्तु इति अस्माभिः निदर्शनायाः आदौ भेदद्वयं परिकल्प्यते, परन्तु असम्भववस्तुसम्बन्धनिदर्शना कतिविधा भवति इति प्रश्नः आगच्छति। तर्हि एकवाक्यगता अनेकवाक्यगता इति द्विधा विभक्ता भवति। तर्हि असम्भववस्तुसम्बन्धनिदर्शना द्विविधा वर्तते। कति उपरूपकाणि सन्ति? उपरूपकाणां संख्या का वर्तते इति प्रश्नः आगच्छति। तर्हि कति उपरूपकाणि वर्तन्ते? 22, 18, पुनः 20, 16 इति। तर्हि उत्तरं भविष्यति 18 उपरूपकाणि। उपमेयः कीदृशः? प्रकृतः अप्रकृतः उभयं न किमपि। तर्हि उपमेयः प्रकृतः वर्तते। प्रकृतः यथा चन्द्रः नाम चन्द्रः इव सुन्दरं मुखं, चन्द्रः इव मुखं सुन्दरं प्रतिभाति। तर्हि अत्र चन्द्रः उपमानः, सः तु अप्रकृतः वर्तते। उपमेयः अस्ति मुखं, सः प्रकृतः वर्तते। तर्हि उपमेयः प्रकृतः भवति। उत्तरं भविष्यति उपमेयः। सति हेतौ फलाभावे, हेतुः अस्ति, पश्यतु विभावनायां हेतुं विना कार्योत्पत्तिः भवति। अत्र उच्यते हेतौ सति, उभयत्र सप्तमी एकवचनं, हेतु इत्यस्य सप्तमी एकवचने हेतौ, सन् इत्यस्य सप्तमी एकवचने सति। तर्हि हेतुः वर्तते परन्तु फलस्य अभावः अस्ति, कार्याभावः वर्तते। तर्हि सति हेतौ फलाभावः किमुच्यते? यदि हेतुः अस्ति परन्तु फलस्य अभावः अस्ति तर्हि तत्र किं भवति? तर्हि तत्र समासोक्तिः न भवति, पुनः स्वभावोक्तिः अपि न भवति, दुरूहार्थः नास्ति, पुनः हेतुं विना कार्योत्पत्तिः भवति विभावना। तर्हि अत्र विशेषोक्तिः एव भविष्यति, विशेषोक्तिः। दिव्यादिभ्यः नायकः कीदृशः? दिव्यादिभ्यः नायकः, तर्हि अत्र नायकानां भेदः, यथा नाटके आगच्छति सः राजर्षिः भवतु, दिव्यः भवतु, दिव्यादिभ्यः भवतु। तर्हि अत्र श्रीकृष्णः दिव्यः भवति, दुष्यन्तः राजर्षिः भवति, चाणक्यः तु ऐतिहासिकः नायकः अस्ति, इतिहासप्रसिद्धः। तर्हि दिव्यः पुनः अदिव्यः नाम दिव्यः अपि नराभिमानी वर्तते। तर्हि सः कः? श्रीरामः, प्रभु श्रीरामः, मर्यादापुरुषोत्तमः। तर्हि सः एव दिव्यादिभ्यः, दिव्यत्वं पुनः नराभिमानी अस्ति, अतः अदिव्यः अपि। तदनन्तरं किमस्ति? तवास्मि गीतरागेण हारिणा प्रसभं हृतः, एष राजेव दुष्यन्तः सारङ्गेणातिरंहसा इति सूत्रधारस्य उक्तिः वर्तते अभिज्ञानशाकुन्तले। अत्रापि प्रस्तावना भवति, पुनः झटिति अत्र मृगस्य वृत्तान्तः अस्ति, ग्रीवाभङ्गाभिरामम् इति उक्त्वा दुष्यन्तः प्रविशति आश्रमे। तर्हि तत्र पात्रस्य प्रवेशः भवति, पात्रप्रवेशः अस्ति चेत् प्रस्तावना, परन्तु अत्र किमस्ति? साम्यं वर्तते, समानता अस्ति, अतः कथोद्धातः उद्घात्यकः अवलगितं प्रवर्तकमिति। तर्हि एतस्य उत्तरं भविष्यति अवलगितं। यत्र अवलगितं नाम एकस्मिन् उभयोः ग्रहणं भवति, सादृश्यं भवति, तर्हि एतस्य उत्तरं भविष्यति अवलगितम्। अभिज्ञानशाकुन्तलस्य प्रस्तावना अवलगितस्य भेदः वर्तते, तत्र अवलगितं प्रस्तावना भवति। पुनः मुखसन्धेः कति अङ्गानि भवन्ति? मुखसन्धिः वर्तते, मुखसन्धेः कति अङ्गानि? सन्ध्यङ्गविषये तु एकः प्रश्नः भवति, अहम् इतोपि त्यक्तवान्, नाम सन्धीनाम् अङ्गानां नामानि यानि सन्ति, सन्धेः यानि अङ्गानि सन्ति तानि अपि नामानि आदाय अपि प्रश्नः भवितुम् अर्हति। भवन्तः किञ्चित् नामानि स्मरन्तु। नाम्नः लक्षणं मास्तु अङ्गस्य लक्षणं, परन्तु अस्माभिः तु अवश्यं ज्ञातव्यं तत् नाम कति अङ्गानि भवन्ति, पुनः किम् अङ्गं कस्य वर्तते इति। तर्हि मुखसन्धेः कति अङ्गानि भवन्ति? एतस्य उत्तरं भविष्यति 12। तदनु फलस्य प्रथमः हेतुः कः? प्रथमः हेतुः कारणं, प्रथमं कारणं किं फलप्राप्तेः? इदानीम् अस्माभिः उद्योगप्राप्तिः भविष्यति, SSB परीक्षायाम् उत्तीर्णः भविष्यामः, तर्हि एतस्य फलस्य प्रथमः हेतुः कः वर्तते? बीजं किम्? इच्छा। तर्हि अत्र प्रथमः हेतुः फलस्य वर्तते बीजम्, उत्तरं भवति। कार्यं प्रयत्नः बिन्दुः न भवति, अनन्तरम् आगच्छति। तर्हि बीजम् एव प्रथमः हेतुः वर्तते फलस्य।
तदनु कुलपत्यङ्के रावणजटायुसंवादः कीदृशः वर्तते? रावणजटायुसंवादः तु प्रासङ्गिकं कथावस्तु अस्ति, पुनः प्रदेशस्थं वर्तते। तर्हि बीजं पताका कार्यं प्रकरी इति अत्र अस्ति। तर्हि कुलपत्यङ्के रावणजटायुसंवादः तत्र प्रकरी भविष्यति। अनायासकृशं मध्यमसङ्कतरळे दृशौ आभूषणमनोहारी वपुर्वयसि सुभ्रुवः। काचित् नायिका अस्ति, रमणी अस्ति, तस्याः सुभ्रुवः वयसि वपुः आभूषणमनोहारी, भूषणेन विनापि सौन्दर्यं भवति, मनोहारी। पुनः मध्यमभागः, मध्यम् इति अस्ति, मध्यं नाम कटिप्रदेशः अनायासकृशं, परिश्रमेण विनापि कृशं भवति, कृशत्वम् अस्ति। पुनः सङ्कतरले दृशौ नाम चञ्चल भवति, चञ्चल भवति, असङ्कतरले शङ्कां विना, भयेन विनापि चञ्चलता अस्ति नेत्रे। तर्हि एतस्य हेतुः कः? वस्तुतः वयः वर्तते। तर्हि अत्र प्रसिद्धः हेतुः नास्ति, परन्तु अप्रसिद्धः हेतुः उक्तः अस्ति। निमित्तं तु अत्र उक्तं वर्तते वयसि इति। तर्हि अत्र एतस्य उत्तरं किं भविष्यति? विभावना एव भविष्यति। यतोहि विना हेतुं कार्योत्पत्तिः। अनायासकृशं, परिश्रमः नास्ति परन्तु मध्यं कृश वर्तते। शङ्का नास्ति परन्तु तरले दृशौ स्तः, दृशौ नाम नेत्रे, दृक् दृशौ दृशः। पुनः भूषणं नास्ति, मनोहारी वपुः अस्ति, तर्हि अभूषणमनोहारी। तर्हि हेतुं विना कार्योत्पत्तिः भवति चेत् विभावनालङ्कारः। पुनः विभावना द्विधा भवति, तत्र निमित्त हेतुः, पुनः उक्तनिमित्त अनुक्तनिमित्त। अत्र वयसि इति अप्रसिद्धहेतुः उक्तः अस्ति, निमित्तकारणम् उक्तं वर्तते। तर्हि अत्र उक्तनिमित्तभेदः भवति वयसि इति उक्तत्वात्। शब्दार्थयोः अस्थिराः धर्माः के? अस्थिराः धर्माः के? अलङ्काराः एव भवन्ति। स्थिराः तु गुणादयः भवन्ति, त्रिवृत्तयः, रीतयः, गुणाः एते स्थिराः भवन्ति धर्माः। अलङ्काराः तावत् अस्थिराः धर्माः भवन्ति। तदनु यत्र मुख्यफलोपायः उद्भिन्नः भवति, गर्भतः अधिकः। किञ्चित् वक्तुमिच्छामि, गर्भतः अधिकः, गर्भात् परं। तर्हि मुखं प्रतिमुखं गर्भः विमर्शः निर्वहणः इति। तर्हि गर्भतः अधिकः यदि अस्ति तर्हि किं भविष्यति? गर्भात् परं किं? विमर्शः। तर्हि उत्तरं भविष्यति विमर्शः। पुनः सापाद्यैः सान्तरायः भवति, साप इत्यादीनां प्रयोगः भवति। तर्हि भवन्तः किञ्चित् गर्भतः अधिकः इति एतत् स्मरन्तु। अत्र अधिकः इति खण्ड अकारः भवेत्, लेखने किञ्चित् त्रुटिः अस्ति। प्रकरणे नायकः भवति, प्रकरणे कीदृशः नायकः भवति? नायकः कीदृशः वर्तते प्रकरणे? धीरोदात्तः, धीरोधत्तः, धीरप्रशान्तः, धीरललितः। तर्हि धीरोदात्तः तु नाटके भवति। नायकस्य कति भेदाः यदि भवन्ति तर्हि 4 भेदाः भवन्ति नायकस्य। एते भेदाः वर्तन्ते। तर्हि एतेषु भेदेषु प्रकरणे नायकः कः? अस्माकं पाठ्यक्रमे प्रकरणमपि दत्तमस्ति। तर्हि प्रकरणस्य नायकः कीदृशः भवति? तर्हि प्रकरणस्य नायकः धीरप्रशान्तः भवति। धीरप्रशान्तः, धीरप्रशान्तकः अपि कुत्रचित् दृश्यते। तर्हि अत्र परीक्षायाः समाप्तिः भवति। भवन्तः सम्यक्तया पठन्तु। परीक्षायाः कृते भवतां सर्वेषां कृते शुभकामनाः। यदि अङ्काः न्यूनाः सन्ति चिन्ता मास्तु, परिश्रमः नास्ति अतः अङ्काः न्यूनाः, अतः तस्मिन् विषये चिन्ता मास्तु। भवतां सर्वेषां कृते हार्दिक्यः शुभकामनाः। ईश्वरस्य आशीर्वादेन भवन्तः सर्वेपि सफलाः भवन्तु इति अहं कामये। ईश्वरस्य आशीर्वादः सदा सर्वदा भवतु भवताम् उपरि। भवन्तः सर्वेपि सफलाः भवन्तु। यदि इदानीं पर्यन्तं न पठितं यूनिट् 5 अथवा साहित्यदर्पणः ग्रन्थः एकवारं पठन्तु। अहं प्रत्येकम् अंशस्य वीडियो अपि निर्मितवान्। अहं न वदामि मम वीडियो पश्यन्तु इति। भवन्तः यथा कथञ्चित् सिद्धतां कुर्वन्तु, परन्तु न्यूनातिन्यूनम् उद्योगः तु प्राप्तव्यः, वृत्तिः अवश्यं प्राप्तव्या। सा विद्या या नियुक्तये इदानीम् अस्ति समाजे। पूर्वं विमुक्तये इति आसीत्, इदानीं तु नियुक्तये। अतः मित्राणि, भवतां सर्वेषां कृते नैके धन्यवादाः। यदि भवन्तः चिन्तयन्ति एषः प्रयासः अन्येषां कृते अपि उपकाराय कल्पते, अनेन अन्येपि उपकृताः भविष्यन्ति संस्कृतछात्राः, तर्हि भवन्तः किञ्चित् एकं सहयोगं कुर्वन्तु, एतत् अन्येभ्यः प्रेषयन्तु। ये केपि संस्कृतं पठितुम् इच्छन्ति, व्याकरणं पठितुम् इच्छन्ति, शास्त्राणि अधिगन्तुम् इच्छन्ति, तर्हि तान् वदन्तु। ते सब्स्क्रैब् कुर्वन्तु। एकवारं सब्स्क्रैब् कुर्वन्ति तर्हि नोटिफिकेशन् तेषां कृते गच्छति। गृहे उपविश्य प्रत्येकम् अंशस्य अध्ययनं कर्तुं शक्नुवन्ति। यादृशः सहयोगः आवश्यकः भवन्तः साक्षात् सूचयन्तु, वैयक्तिकं सूचयन्तु, वाट्सप् माध्यमेन सूचयन्तु। अहम् अवश्यं पठने सहयोगं करिष्यामि इति विश्वासः मयि भवतु।
भवतां सर्वेषां कृते पुनः पुनः शुभकामनाः वितीर्यन्ते। जयतु भारतं, जयतु संस्कृतं। वयं पुनर्मिलामः। अत्र अस्माभिः सब्मिट् क्रियते। पुनः सब्मिट् यदा क्रियते अत्र स्कोर् अपि आगच्छति, भवन्तः द्रष्टुं शक्नुवन्ति। पश्यन्तु, अत्र 50तः 50 प्रश्नाः अस्माभिः समाहिताः। पुनः सर्वेषां प्रश्नानाम् उत्तरमपि सम्यक् अस्ति। अस्तु, वयं पुनर्मिलामः। धन्यवादाः।